ॐ ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रुतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्राममगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् हरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मकोऽन्येष तेजस्वी रश्मिभावनः एष देवान् सुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्धप्रजापतिः महेन्द्रो धनदः कालो ह्यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या ह्यश्विनो मरुतो मनुः वायुर्वह्निप्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्य खगपूषां गभस्तिमान् सुवर्णसदृशो भानु हिरण्यरेता दिवाकरः हरिदश्वसहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मतनः शम्भुस्त्वाष्टामार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी रुग्णजुस्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीतिफ्लमङ्गमः आतपी मण्डली मृत्यु पिङ्गळः सर्वतापनः कविर्विश्वो महातेज रक्तसर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाध्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानामच्युतेशाय सूर्याय दित्यवर्चसे भास्वते सर्वभक्षाय रौद्रये वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिर्निघ्नाय रुचये लोकसाक्षिणे नाशत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागृति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येनमापत्स्यु कृत्येषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिं एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगामथ यथागतम् एतच्छुत्वा महातेज नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवप्रयतात्मवान् आदित्यप्रेक्ष जप्त्वा तु परं हर्षमवाप्नुवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महतां वधे तस्य धृतो भवत् अथ रविरवन्निरीक्ष्य रामं मुदितमना परमं प्रहृष्यमाणः निशिचरपतिसंशयं विधित्वा सुरगणमध्यगतो वचस्वरेति इति श्री आदित्यहृदयस्तोत्रोत्सवम्।